ओम श्री परमात्मने नमः। अथ गीता ध्यानम्। ओम पार्थाय प्रतिपोथितां भगवता नारायणेन स्वयं व्यासेन कृतितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ततामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दाय दत्तप्रणीत येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुदं देवं कंसचाणूरमर्दनं देवगी परमानन्दं कृष्णौ वन्दे जगद्गुरुं। भीष्मद्रोणजय जयद्रथजला कान्तारनीलोत्पला शल्यक्रागवदी कृपेण वगनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोतीर्णा खलु पाण्डवैरणनदी कैवर्तः केशवः पाराशर्यवसः सरोजममलं गीतार्थकन्धोत्कटं नानाज्ञानककेशरं स्थरिकथा सम्बोधना बोधितं लोके सच्चन षट्पथैरगरगः देवीयमानं मुदा भूयात् भारतपङ्कजं कलिमलप्रध्वंसिनः श्रेयसे मूगं करोति वाचालं पङ्कुल्लङ्कते प्रीतिरिं यत्कृपादकमौ वन्दे परमानन्दमाधवम्। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णुः पदमवाप्नोति भयजो शोकातिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति कि पापानि पूर्वजन्मकृतानि च। मलनिर्मोसनं पुंसां जलस्नानं दिने दिने सकृत् गीतां पसिस्नानं संसारमलनाशनं। गीता सुखिता कर्तव्या इमन्यै शास्त्रै विस्तरैः या स्वयं बद्मनाभस्य मुखपद्मात् विनिश्रुता। भारतामृत सर्वस्वं विष्णोर्वक्रात् विनिश्रितं गीता गङ्गोदकं बीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषतो कावक तोक्ता गोपालनन्दनग पातो वत्सत्सुतिर्भोक्ता दुग्धं गीतामृतं महत्। एकं शास्त्रमिदं देवगी पुत्रगीतं एको देवो देवगी पुत्र एव एको मन्त्र तस्य नमानि यानि कर्माप्येकन्तस्य देवस्य देवा शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनचतुर्षं मेघवर्णं सुपाङ्गं लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुदग स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्ख्यपदक्रो
निषदैः गायत्यं साम सामकाः ध्यानावस्थिततत्ततने मनसा पश्यन्ति यै योगिनः यश्यन्थन्न विदुषुरासुरगणाः देवाय तस्मै नमः। अथ गीताध्यानं सम्पूर्णम्। ॐ श्री परमात्मने नमः। अथ प्रथमोऽध्यायः अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव समकुर्वत सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढन् दुर्योधनस्तथा आचार्यमुखसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमगतिं समूं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराडश्च त्रिपतश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् गुरुजित्कुन्दिपोजश्च शैत्यश्च नरपुङ्गवः युधामन्युस्तविक्रान्तः उत्तमौचाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधत्त विचोतम नायका मम सैन्यस्य सैन्यार्थं तान् प्रवीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समतिञ्जयः अश्वत्थाम विकर्णश्च सौमदतिस्तथैव च अन्ये सबः वसुराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रकरणाः सर्वे युद्धविशारदाः अपर्याप्तं ततस्माकं बलं भीष्माभिरक्षितं प्रियतां द्वित्थमे तेषां बलं भीमाभिरक्षितम् अयनेषु सर्वेषु यथा भागमवस्थिताः भीष्ममेवापि रक्षन्तु भवन्तस्त सर्व एव हि तस्य सञ्जयन् हर्षं कृत्वा ते पितामहाः सिंहनाथौ विनद्योचैः शङ्गन् दद्मौ प्रतापवान् ततः शङ्कासपेर्यश्च पणवाणककुमुहाः सगसैवाप्यगन्यन्त ससप्तस्तु मूलोऽभवत् ततः श्वेतैर्युक्ते मगतिस्यन्तने स्थितौ माधवाः पाण्डवाश्चैव दिव्यौ शङ्कौ प्रथमतः पाञ्चजन्यं कृषिकेशः देवदत्तं धनञ्जयः पौण्ड्रान् दद्मौ मगाशङ्खं भीमकर्मा वृकोदरः अन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः शकदेवश्च सुकोसमणिपुष्पकौ काश्यश्च परमेश्वासक शिखण्डी च महारथः धृष्टद्युम्न सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु तन्मुखः पृथक् सकोशतातराष्ट्राणां पृथया निव्यधारयत् नभश्च पृथिवी चैव तुमुलो वियनुनादयन्
वस्थितान् दृष्ट्वा तातराष्ट्रान् कविध्वजः प्रवर्तु सस्तर सम्पाते धनुरुद्यम्य पाण्डवः कृति कृति कृषिकेशन् तथा वाक्यम् इदमाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतन्निरीक्षेऽहं योद्धुं कामानवस्थितान् कैर्मया योद्धव्यम् अस्मिन् रणसमुद्यते योत्स्यमानानवेक्षेषम् ययेतेऽत्र सताः तातराष्ट्रा दुर्बुद्धेः यद्धे प्रियसी गीर्षहवः संजय उवाच एवमुक्त्वा कृषिकेशः गुडाकेशः भारत सेनयोरुभयोर्मध्ये शता स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुक्तः सर्वेषां च महीक्षिताः उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति तत्रा पश्यत् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यमातुलान् पितॄन् पुत्रान् पौत्रान् सखींस्थिताः स्वसुरान् सुक्रत चैव सेनयोरुभयोरपि तान् च मीक्षय कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषिदन्नितमब्रवीत्। अर्जुन उवाच दृष्ट्वेवं स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम शीतन्ति महात्राणि मुखं च परिष्यति वेपतुस्तच्छरीरे मे रोमहर्षश्च जायते काण्डीवं स्रंसते हस्तात् त्वक् चैव परित्यक्यथ न च शक्नोम्यवस्थातुं परमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे नागाङ्क्षेष विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगय जीव देशना येषामर्थे काङ्क्षितन्नः राज्यं भोगस्य सुखानि च दयिमेव स्थितयुद्धे प्रणांस्य त्यक्त्वा तानि च आचार्य पितरः पुत्राः स्तथैव च पितामहाः मातुला स्वसुराः पौत्राः शाला सम्पन्निनस्तथा एदन् हन्तुमिच्छामि नथोऽपि मधुसूदन अभित्रैलोक्यराजस्य हेतोः किन्नु मही कृते निहत्य तात्राश्राणः का प्रतिज्ञान जनार्दन पापमेवा श्रेये दस्मान् हत्वैतान् तथायिनः नार्हा वयं हन्तुं तात्राष्टा स्वबान्धवान् स्वचनं हि कथं हत्वा सुखनिश्चायम माधव यदप्येतेन पश्यन्ति लोभो बहदसेतशः कुलक्ष्य कृतं दोषं मित्रलोकेश पातकम्
कथन्न ज्ञेयमस्मापि कथन्नयेयमस्माभिः पाप पाप पापातस्मानिवर्तितुं कुलक्ष्य कृतं दोषं प्रपश्य जनातन कुलक्षे प्रणश्यन्ति कुलधर्माशनातनाः धर्मे नश्च कुलकृष्णम् अधर्मोऽपि भवत्युत अधर्माभिभावात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्षणेये जायते वर्णशङ्करः शङ्करो नरकायैव कुलज्ञानां कुलक्षय वदन्ति पितिरोह हेयेषां पिण्डोतक्रियाः दोषैरेदै कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्मा च शाश्वताः उत्सन्न कुलधर्माणं मनुष्याणां जनातन नरके नियतौ वाचः भवद्गीतनु शुश्रुतं शुश्रुम अहो तपत महत्पापं कर्तव्यसिद्धा वयं यत्राच्य सुखलोपेन हन्तुं स्वजनमुद्यताः यदि मा प्रतिकारम् असस्त्रं शस्त्रबाणयः तात्रासारणे हन्युः धन्ये क्षेके मतरं भवेत् संजय उवाच एवमुक्त्वार्जुन सङ्ख्येय रथोपस्थ उपाविशत् विसृञ्चय जसरं चापं शोकसौ विघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच लन्तता कृपयाविष्टम् अश्नुपूर्णे कुले क्षणम् विषितं तमितौ वाक्यम् उवाच मधुसूदनः। श्रीभगवान् उवाच कुतस्वाकस्मलमिदं विषमेशमुपस्थितम् अनार्यजुष्टमश्वर्ग्यम् अकीर्तिकरमर्जुन क्लैप्यम् आस्मकमौ पार्थ नैतत्त्वय्युपपद्यते क्षुत्रं कृतय दौर्बल्यम् त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं साङ्ख्ये द्रोणक्षमधुसूदन इषिभिः प्रतियोत्स्यामि पूजार्हर्वरिसूदन गुरुण हत्वा हि महानुभाव श्रेयो भोक्तुं वैक्षभिकलोके हत्वाटकामां सुकुरुणीयैव पुञ्जीयपोहान् रुतिरप्रतितान् न चैतत् विद्मः कतरन्नो करीयः यत्पादय मे यदि वा नो जयेयुः ज्ञानेव हत्वा न जिजीविषामः देवस्थिताः प्रमुखे दातराष्ट्राः कार्यन्यतोषोपभगतः स्वभावः पृच्छामि त्वां धर्मसम्मूढसेताः यच्चरेयश्यान् निश्चितं ब्रूहि तन्मे शिष्यस्तेहां शाधिमान् त्वां प्रपन्नं
न हि परश्यामि ममाप्नुयात् यच्छोगमुच्चोषणमिन्द्रियाणाम् अवाप्य पुमावसस्पत्मनमृथम् राज्यं सुराणमभिचाधिपत्यम् सञ्जय उवाच एवमुक्त्वा कृषिकेशं सुडाकेशः परन्तप नयोदस् इति गोविन्दम् उगत् उगत् उगत्वा दूष्मणीप भूवः तमुवाचा कृषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषितन्तमिथौ वचः श्रीभगवानुवाच वचोच्यानान् वचोऽसस्त्वम् प्रज्ञावातांश्च बाहशे कथाशून कथाशींश्च नानुशोषन्ति पण्डिताः न त्वेवाहञ्चाधुनाशं न त्वन्नेमे जनातिभः न चैव न भविष्याम सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहा कौमारै यौवनञ्जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुच्यते मात्रा सास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमपायिनो नित्याग सांसां तितिक्षव भारत यं हि नव्यदयन् त्येयते पुरुषं पुरुषर्षभ समदुःखसुखण्डीरम् सोममृत्युदया कल्पते नानास्तो विद्यते भावः नाभावो विद्यते सतः उपयोरपि दृष्टोऽन्तः मनस्योदत्पदर्शिभिः अविनास्ति तुद्विद्धि येन सर्वमिदं ततम् विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हसि अनन्तवन्त इमे देहाः नित्यस्योक्ता शरीरिणः अनाशिनो ब्रह्मेष्य तस्माद्युत्यश्व भारत ययेनौ वेन्ति हन्तारां यश्चयनं मन्यते हतम् उभौ न विशानीतः नायं हन्ति न हन्यते न चायते म्रियते वाक्ता चिता न चायते म्रियते वाक्तासित् नायं भूत्वा भविता वा न भूयः अचो नित्यः शास्त्रोऽयं पुराणः हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं ययेनमचमव्ययं कन्दंश्च पुरुषः पार्थ गङ्गादयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि कृपाणि नरोपराणि तथा रीणानि विहाय जीर्णान्यन्यानि शय्यादि नवानि देहि नैनं सिन्पन्ति शस्त्राणि नैनं दहन्ति बाववः नैनं क्लेयन्ते द्याबहेन शोषयति मारुतः अच्छेत् योऽयमताः योऽयम् अक्लेद्यो योषोष्य एव च नित्यः सर्वगतस्थाणु अचलोऽयं सनातनः अथ चैनं नित्यश्चाजातं नित्यौ वा मन्यसे मृतं न ताभित्वं महाबाहो नैवं सोऽसितुमर्हसि जातस्य कृतवो मृत्युः दुर्वं जन्म मृतस्य च तस्मात्
परिकार्येते न त्वं शोषितुमर्हसि। आचार्यवत् पश्यति कश्चिदेनम् आचार्यवत् वदति तथैव चान्यः आचार्यवश्चयनमन्यः शृणोति श्रुत्वाप्येनौ वेतन चैव कश्चित्। देहि नित्यवत्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं योषितुमर्हसि। स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि। धर्मयाधि युद्धाचरेयोऽन्यत् सक्रियस्यश्न विद्यते। यत्रुचया सोपपन्नं स्वर्गद्वारमभावृतं सुखिनः सत्रियाः पार्थ लभन्ते युद्धमीदृशम्। अदसेतुवमिमं धर्म्यं सङ्ग्रामं न करिष्यसि। ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयन्ति ते त्ययाम्। सम्भावित्यस्य कीर्तिः मरणादिरुच्यते। भयात् रणता भरतं नमस्यन्ते त्वां महारथाः। येषात् सत्त्वं बहुमतः भूत्वा यास्यसि लाघवम्। अवाच्य वातां स्तपः बहून् वदिष्यन्ति तवा हिताः। निन्दन्तस्तव सामर्थ्यं ददो दुःखतरन्नु किम्। हदो प्राप्स्यसि स्वर्गं जित्वा भोजक्ष्य महीम्। तस्मादुष्ट कौन्तेय युक्ताय कृतिनिश्चयः। सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ। दत्तो युद्धाय युज्यस्य नैवं पापं वाप्स्यसि। एषा देवहि सांख्येय बुद्धिर्योगो त्रिमिमां शृणु। बुद्धिया युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। नेगा विक्रमणो शास्ति प्रत्यवायो न मिथ्यते। स्वल्पमश्यस्य धर्मस्य प्रयाते महातो भयात्। व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन। बहुशाहो यनन् नन्दाश्च बुद्धयो सायिनम्। यामिमां पुष्पितां वाचां प्रवन्त्य विपश्यचितः। वेदमातारताः पात्र नानायस्तीति वातिनः। कामात्माना स्वर्गभारः जन्म कर्म फलप्रथां। क्रियाविशेष बहुलां भोगैश्वर्ययकतिं प्रति। भोगैश्वर्यप्रशक्तानां या प्रकृत सेतसां। व्यासायात्मिका बुद्धिः समाधौ न विधीयते। त्रैगुण्य विषया वेताग त्रैगुण्यतो भवार्जुन। नृत्वन्तो नित्यस्वस्तग निर्योक्षे आत्मवान्। यावानत्त उतपाने सर्वतः बुलुतोत्तके। दावान् सर्वेषु वेदेषु ब्रह्मणश्च
विजानताः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा फलहे दुर्गुः माते माते सङ्गोत्व दुर्कर्मणि योगस्तः कुर्का कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धयत्योस् समो भूत्वा समत्वयोग उच्यते दूरेण हयवरं कर्म बुद्धियोगो धनञ्जय बुद्धौ चरणं विच्छ कृपाणः फल हेतव योग कर्मषि कौशलं बुद्धियुक्तो जहादीह उपे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योग कर्मसु कौशलं यथा मोह कलीलं बुद्धिर्वयति वयति ऋष्यति तथा कन्तासि निर्वेतं श्रोतव्यस्य श्रुताचय च श्रुति विप्रतिपन्नाते यथा स्थास्ति निश्चला माता वचला बुद्धिः तथा योगमवाप्स्यसि कर्मजं बुद्धियुक्ता हि बलं त्यक्त्वा मनुषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् अर्जुन उवाच प्राङ्क्ष्य कापाशा समाधिस्तस्य केवश स्थितितदीहि प्राक्षेत किमासीत प्रचेत हिम् श्रीभगवान् उवाच व्रजह्याता यथा कामान् सर्वान् पार्थमनोततान् आत्मन्येवात्मना दुष्टः स्थितप्रज्ञस्त ततोच्यते यः सर्वात्राणपिस्ने हतत्वा प्राप्य सुपां सुखं पिनापिनन्ति न त्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता दुःखेष्वनुविघ्नमनाः सुखेषु विगतस्पृहः वीतराः भयक्रोधः स्थितधीर्मुनिरुच्यते यथा संहरते चायं कूर्मोऽङ्कानीव सर्वशः इन्द्रियाणीन्द्रियादेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विजया विनिवर्तन्ते निराता तस्य रस्य देहिनः रचवर्जं रसो यस्य परन्तृष्ट्वा निवर्तते यतथो ह्यपि कौन्तेय पुरुषस्य विभिषिक्तः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गैस्तेषुपजायते सङ्गात् सच्चायते कामः कामात् क्रोधोऽपि जायते क्रोधात् भवति सम्मोहः सम्मोहात् संवृत्तिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विजयानिन्द्रियैश्चरन् आत्मवश्यैव विद्यात्मा परस्तामधिगच्छति प्रसादे सर्वदुःखानां हानिरच्योपजायते
चेते चेतो चेतसो ह्येषु बुद्धिः पर्यविशिष्टिष्ठते नास्ति बुद्धिरनुयुक्तस्य न चायुक्तस्य भावना न चाभावयतश्चान्य चान् शान्तिरिहि अचान्दस्य कुतः सुखम् इन्द्रियाणां हि सरतां यन्मनो विधीयते ततस्य हिरतति परज्ञानं वायुर्नाममि वापसि तस्मात् यक्ष्य महाबाहो निगृहीता हितानि सर्वशः इन्द्रियाणि क्रियादेभ्यः तस्य प्रज्ञा प्रतिष्ठिता ज्ञानी सा सर्वभूतानां तस्यां शाकर्ति संयमी यस्यां च शाकृति भूतानि सा निशा पश्यतो मुन्नेः आपूर्यमाणामचलप्रतिष्ठां समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामाम्यं प्रविशन्ति सर्वे स शान्तिमाप्नोति नम कामकामी विहाय कामान् यश्चर्वान् पुमां सरति निःस्पृहः निर्ममो निरौः कारः स शान्तिमधिगच्छति ओ एषा ब्रह्मि सिद्धिः प्रार्थनैनां प्राप्य विमुह्यति चितिस्वास्यामन्तकालेऽपि ब्रह्मनिर्वाणं ऋच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। ॐ श्री परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच जयाशी चेत्कर्मणस्ते मथा बुद्धिर्जनार्दन यत्किं कर्माणि कोरे मां नियोजयसि केशव यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तथैकौवत निश्चित्य येन श्रेयोगमाप्नुयाम्। श्रीभगवान् उवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् साधुष्टस्य कर्मकृत् कार्यत्येषय वशः कर्म सर्वप्रकृति शैगुणैः कर्मेन्द्रियाणि संयम्य आस्ते मनसा स्मरन् इन्द्रियाणि विमूढात्मा मिथ्याचारश्च उच्यते यस्त्विन्द्रियाणि मनसा नियम्यारापते अर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तश्च विशिष्यते नियतं कुरु कर्म त्वं कर्मज्ञायोग कर्मणः शरीरयात्राभिसध्ये न प्रशित्येत कर्मणः यज्ञाथा कर्मणो यन्त्र लोगोऽयं कर्म बन्धनः तत्तर्दं कर्म कौन्तेय मुक्तः संकः समाचर सकज्ञाना प्रज्ञा सृष्ट्वा प्रोवाच प्रजापतिः अनेन प्रसविष्यत्वम् एष वो स्विष्टकामकृत्
देवान् भाववयदानेन देवदेवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यतः इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः दैतत्तानप्रथायैभ्यः यो भुक्तेस्तेन एव च यज्ञसिष्ठानः सन्तः मुच्यते सर्वकिल्पिषिणः भुञ्जीत देक्त्वहं पापाः ये प्रसन्नात्मा कारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञात् भवति पर्जन्यः यज्ञकर्म समुद्भवः कर्म ब्रह्मो भवौ विद्धि ब्रह्मक्षर समुद्भवम् तस्मात् सर्वकथं ब्रह्म नित्ये यज्ञे प्रतिष्ठितम् एवं प्रभवितं चक्रं नानुवर्तयदीहयः अहामुरिन्द्रियाणि रामः योगं भारत च जीवति यस्त्वात् मरतिरेव स्यात् आत्मतृप्तस्त मानवः आत्मन्येव च सन्तुष्टः तस्य कारण्य विद्यते नैव तस्य कृतेनातः नाकृतेनेह कश्चन नाच्छस्य सर्वभूतेषु कस्य सिद्धर्व्यपाश्रयः नस्मात्तस्य शततं कार्यं कर्म समाचर असंख्या चरन् कर्म परमाप्नोति पुरुषः कर्मैनैव हि संसिद्धिम् आश्रित्वा जनकथायः लोकासङ्गत्रक मेवापि सम्पश्यन् कर्तुमर्हसि यथा सरति श्रेषः तत्तथैवेतरो जनः स यत्प्राणाकृते लोकस्तथन्नुवर्तन्ते न मे पातास्तुति कर्तव्यं त्रिषु लोकेषु कुञ्जन नानावाप्तव्यं वर्तयेव च कर्मणि यदि व्यहन वर्तेयं जादु कर्मण्य तन्त्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वसग उत्सीतेयुरिमे लोकेह न कुर्यां कर्म सेतहम् संकर्ष्य सकर्ताश्याम् उपहन्यामि मा प्रजाः शक्ता कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्यात् विद्वांस्तथा सक्तः शिखीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं च जनयेत् अहज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्ताहमिति मन्यते तद्वित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न चक्षते
प्रकृते गुणं सम्मूढाः सञ्चते गुणकर्मसु दाना कृत्स्नविद्धो मन्तान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्यात्मा यात्मसेतसा निराशीर्निर्ममो भूत्वा यत्यश्वाविगतज्वरः ये मे मतं नितन्कृत्यम् अधिष्ठन्ति न मानवाः श्रद्धावन्तो न शूयन्तः मुच्यते तेऽपि कर्मभिः ये त्वेतपि क्षुयन्तः नानुदिष्टन्ति मे मदं सर्वं ज्ञानाविमूढांस्तान् विद्धि नष्टान् चेतसः सदृश्यन् सेष्टते स्वस्याः प्रकृतेर्ज्ञानवानापि प्रकृति यान्ति भूतानि निकृतिं कर्षयति इन्द्रियस्येन्द्रियाशार्थे रागद्वेषेऽपव्यवस्थितौ दयोर्नवसमा कच्चेत् दौह्ययश्येत परिबन्धिनौ श्रेयान् स्वधर्मो विहुनः परधर्मास्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मोपयो भयावहः अर्जुन उवाच अदकेन प्रयुक्तोऽयं पापाञ्चरति भूविशः अनिच्छन्नपि वार्ष्णेय फलादिव नियोजितः श्रीभगवान् उवाच काम एव क्रोध एषः रजो गुणसमुद्भवः महाशनो महापाप्मो विद्यानेन मिह वैरिणं धूमेनाव्रियतेन् बन्धिः यथादर्शो मलेशन यतोऽल्पे नावृतो कर्पः तथा तेन तमावृतम् आवृतयं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन चेत् इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोह्य यत् एषः ज्ञानमावृत्य देहिना तस्मात्त्वमिन्द्रियाणि यातौ नियम्य भरतर्षभ पाप्मानं व्रजहिज्ञेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि प्राणायाहुः इन्द्रियेभ्यः परं मनसस्तु परा बुद्धिः यो बुद्धे परदस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तप्यात्मना शयि शत्रुं महाभागो कामरूपं दुरोसथम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। ॐ श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः ज्ञानसन्न्यासयोगः। किमकौ विवस्वते योगं प्रोक्तवानयकमव्ययम् विवस्वान् मनवे प्राह मनुरुक्षवाकवे ब्रवीत् एवं परम्पराप्तम् इमं राजस्यो विदुः सकालेनेह महता
योगो नष्टः परन्तप क्षय एवायं मया क्वेद्य योगः प्रोक्तो पुरातनः भक्तोऽसीमेष कासेति रहस्यं चेयतुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयाम् तस्मादौ प्रोक्तवानिति श्रीभगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तवार्जुन धान्यहं वेद सर्वाणि न त्वं वेद परन्तप अजोऽपि सन्नव्ययात्मा भूतात्मानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय संवाम्यात्ममायया यथा यथा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम धर्मस्य तथात्मानां सृजाम्यहम् परित्राणाय साधूनां विनाशाय न चतुष्कृतां धर्मशंसथानार्थाय सम्भवामि युगे युगे जन्म कर्म चेमे दिव्यम् एवं ये वै यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति जोर्जुन वीतरागा भयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भाव माहताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुन वर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षसन्तः कर्माणं सिद्धिं यजन्त इहे देवताः सुकृतं हि मानुषे लोके सिद्धिर्भवति कर्म च साधुर्वन्यमया सृष्टं गुणकर्म विभाषः तस्य कर्तारमभिमां विद्य कर्तारमव्ययं न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहः इति वा योऽपि जनानाति कर्मभिर्न स कर्मत्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतं कृतं किं कर्म किमकर्मेति यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षये शुभात् कर्मोऽनश्यपि बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्यकर्मय पश्येत् अकर्मण्य च कर्मयः सबुद्धिमान् मनुष्या येषु सयुक्तः कृष्ण कर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानानितः कर्माणं दमाहि पण्डितं बुधाः त्यक्त्वा कर्मसङ्गं नित्यापृते निराश्रयः कर्मण्यपि प्रवृत्तोऽपि नैव किञ्चिरोति ईशः निराशीर्यति चित्तात्मा त्यक्त्वा सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नोति किल्बिषम् यतृच्छालाप सन्तुष्टः तत्त्वन्तावादितो विमत्सरः समसितावशिष्टौ च कृत्वापि न निपत्यते गतसङ्कस्य मुक्तस्य ज्ञानवस्थितचेतसः ज्ञानाय सरतं कर्म समग्रं प्रविलीयते ब्रह्मापनं ब्रह्म हविः
ब्रह्माणौ ब्रह्महीतहं ब्रह्मैव तेन कन्तव्यं ब्रह्म कर्मषि मातिना दैवमे वापरे अन्यं योऽपि न पर्युपपाशते नावपरे यज्ञं यज्ञेनैव क्षुप्पति श्रोत्रादीनीन्द्रियाण्यन्त्य संयमाग्निषु सुप्पति सप्तान्ती न विषायानन्य इन्द्रियाग्निषु सुप्पति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि सापरे आत्मसंयमयोगाग्नौ सुप्पति ज्ञानदीपिते द्रव्ययज्ञास्तभो यज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञास्त यतयः संसितौ वरदाः अबेन सुप्पति प्राणं प्राणे पानं तथा परे प्राणापानगति कृत्वा प्राणायामपरायणाः अपरानियताहाराः प्राणेषु जुह्वति सर्वेप्यते यज्ञविधो वितः यज्ञच्च पित कल्पशाः यज्ञशिष्टामृत भुजः यान्ति ब्रह्म सनातनं नायल्लोको स्तययज्ञस्य बुधोऽन्यक्य पुरुषत्तम एवं बहुविधा यज्ञा विधात ब्रह्मणो मुखे कर्मजान् वित्तितान् सर्वान् एवं ज्ञात्वा विमोक्षयसे श्रेयान् द्रव्यमयान् यज्ञात् यज्ञनः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन प्रपन्नेन सेवया उपदेक्षयन्ति ते ज्ञानं ज्ञानिनस्तत्त्वधर्मशिनः यज्ञात्वान् पुनर्मोहं एवैयास्यसि पाण्डव येन भूतान्यक्षेयेन रक्षयस्यात्मनो दोमयि अभिषेतसि पापेभ्यः सर्वभ्यः पापकृतमः सर्वं ज्ञानफल वेनैव वृषीणं सन्तरिष्यसि यतैतांसि भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निश्चर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्सवयै योगसंसिद्धः कालेनात्मी विद्यति श्रद्धवा वल्लभते ज्ञानं तत्परस्यते प्रियः ज्ञानं लभन्त्वा प्रां शान्तिम् असिरेणाति गच्छति अन्यशास्त्रततानश्च संशयात्याम विनश्यति न सुखं संशयात्मनः योगसन्न्यास कर्मणां ज्ञानसञ्जिन्या छिन्न संशयम् आत्मवन्तन्न कर्माणि निबध्नन्ति नज्जय तस्माद् ज्ञानां सम्भूतं संज्ञानसिनात्मनः
चित्तैवनं संशयै योगम् आदिष्ठो तिष्ठ भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्म संन्यास योगो नाम चतुर्थोऽध्यायः। ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः कर्म संन्यास योगः। संन्यासं कर्मणां कृष्ण पुनर्योग संसति यच्चरेतो योगं वेगं तन्मे ब्रूहि निश्चितं संन्यासं कर्मयोगस्य निःश्रेयसुकरौ भवौ दायोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते ज्ञेयश्च नित्यः संन्यासी यो न द्वेषि न काङ्क्षति निर्द्वन्द्वो हि महाभागो सुखं बन्ध्योत प्रमुच्यते सांख्योगौ पृथक् बालाग प्रभवन्ति न पण्डिताः एकमभ्यास्थितस्मय सम्यक् उभयोर्विन्दते फलं यस्याङ्कैः प्राप्यते स्थानां तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति संन्यासस्तु महाबाहो दुःखमाप्तुम योगः योगयुक्तो मुनि ब्रह्म न सीरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्विबन् स्वशन् प्रलभन् विसृजन् कृषन् उन्मिषन् निमिषन्नपि इन्द्रियाणि निन्द्रियादेषु वर्तन्ते इति तारयन् प्रपन्ययाताय कर्माणि सङ्गं त्यक्त्वा करोति यः लभन्ते न च पापेन पद्मपत्रमिवाम्पसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति शङ्कं त्यक्त्वा शुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नस्तिकिम् अयुतः कामकारेण बले शक्तो निबध्यते सर्वकर्माणि मनसा संन्यासे सुखौ वसि नवद्वारा बारे बुरे देहि नैव कुर्वन्न कारयन् नगर्कृत्वन्न कर्माणि लोकस्य सृजी पृथुः न कर्म फलं कैयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्य सित्पापं न चैव सकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्मतः ज्ञानेन तु ज्ञानं येषां नाशितमात्मनः तेषामातीत्य ज्ञानं प्रकाश्यति तत्परं तद्बुद्धयस्तथा मानस्तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूत कल्मषाः विद्या विनय संपन्ते ब्रह्मणे कवि हस्तिनी क्षीणी सुनी चैव स्वपाकेश पंडिता समदर्शिनः इकैव दर्जितः सर्गो येषां सांसे स्थितं मनः निर्दोषं
हि समं ब्रह्म तस्मात् ब्रह्मनिधे स्थिताः न प्रविशेत् प्रियं प्राप्य नोद्विचेत् प्राप्य सा प्रियं सत्स्त्रबुद्धिसम्मूढः ब्रह्मविद्धि ब्रह्मणि स्थितः ब्रह्मास्परश्ये वस्किथात्मा विन्दत्यात्मनि यत्सुखं सब्रह्मयोग युक्तात्मा सुखक्षय मनुष्यते ये हि संस्पृशायोः दुःखयोन एव ते आत्यन्तवन्तः कौन्तेय न तेषु रमते पुतः शको नोदी हैव यशोडुं प्रोक्षरीरविमोक्षणात् क्रोधोत्पवौ वेकं सयुक्तः स सुखी नरः यो न सुखोऽन्तरारामः तथा नस्तर्जयोतिरेवयः स योगी ब्रह्म निर्वाणं ब्रह्मभूतोति गच्छति लभन्ते ब्रह्म निर्वाणं विशेषय्य क्षीण किल्मषाः सन्नद्वैतायतात्मानः सर्वभूतहिते मरताः कामक्रोधवियुक्तानां यतीनैव यतसेतसाम् अभितो ब्रह्माणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्वाक्यां चक्षुषैवन्मात्रे भ्रुवोः प्राणाभानौ समौ कृत्वा नाचप्यन्तरचारिणौ यथेन्द्रियमनो बुद्धिः मुनिर्मोक्षय परायणः विकस्ते चापयक्रोधः यः सता मुक्त एव च भोक्तारं यज्ञताशां सर्वलोकं महेश्वरं सुखकृत्वं सर्वभूतानां ज्ञानात्मानां शान्तिं ऋच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ षष्ठोऽध्यायः आत्मसंयमयोगो नाम योगः। श्रीभगवानुवाच अनाश्रितं कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च निर्नसाक्रियः यं सन्न्यासमित प्रागुरु योगन्धौ वित्ति पाण्डव न तौ सन्न्याससङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगरूढस्य तस्यैव समकारणमुच्यते यदा हिनेन्द्रियादेषु न कर्मस्वनुसज्जते सर्वं संकल्पसन्न्यासी योगरूढस्तथेतोच्यते नात्मानमपाशतयेत् आत्मवह्यात्मानो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनाधितः अनात्मनस्तत्सत्त्वे वर्तेतात्मैव सत्त्वतुः जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानवमानयोः ज्ञानविज्ञानप्रात्मात्मा कूटस्थो विजितेन्द्रियः
युक्षयते योगी समलोष्टास्ममका काञ्चनः सुकृतो सुकृतन् मित्रयार्युध सीनं मत्यस्तत्वेत्स्य पन्तुषु साधु स्वपि च पापेषु समद्बुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मनं रजसि स्थितः एकागीयत सिद्धात्मा निराशिरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमाशनमात्मनः नात्युच्च सरितन्नातिनानीचं शैलाञ्चिन रुचोत्तरं तत्रैकाग्रं मनः कृत्वा यदचित्तेन्द्रियक्रियः उपविश्याशेन युज्यात् योगमात्मविशुद्धये समं कायशीतो सीयगोग्रीवम् धारयन्नचलं स्थिरः संप्रेक्षेणाति पाक्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगदधीर्षि ब्रह्मणोऽसारि व्रते स्थितः मनः संयम्यमच्चितः युक्त आशीतमत्परः यन्यन्नेवं सदात्मानं योगी नियतमानसः शान्तिर्निर्वाणपरमां संस्थामति गच्छति न ततस्तु योगोऽस्ति न चैकान्तम न स्नतः न साधिस्वप्ननशीलस्य यात्रतो नैव जार्जुन युक्ताहारविकारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावपोतस्य योगो भवति दुःखः यथा हि विनयन् चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तथा यथा दीपो निवादस्तः नेकथे शोपमे स्मृता योगिनो यतसिद्धस्य यज्ञथो योगमात्मनः यत्रो भरमते सिद्धं नित्ययोगसेवया यत्र सैवात्मा नात्मानं पश्यन्नात्मनि दुष्यति सुगमात्यन्तिकै यत्तत् बुद्धिङ्क्राक्य मतीत्रियं वेति यत्र न शैवायं स्थितश्चलति तत्त्वतः यल्लत्वा चापरल्लापं मत्यन्तेनाधिकन्ततः यस्मिन् स्थितो न दुःखेन पूर्णापि विसाल्यते तौ विद्या दुःखचैयोगं योगैयोगञ्चन् सन्नितं ससन्निश्चयने योक्तव्यः योगो निर्विण्णचेतसा संकल्प प्रभवान् कामान् त्यक्त्वा सर्वान् शेवशः मनसैवेन्द्रियं कामं निनियम्य समन्तगत ससैनः परमेत् बुद्ध्या कृतीतया आत्मसंस्थतं मनः कृत्वा न किञ्चिदपि सत्यतु यतो निश्चरति मनः सञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव विषण्ययेत्
समलसं हेयनं योगिनं सुगमुत्मनम् उपैति सान्तरजं रङ्गभूत कल्मषं यज्जन्मनेवं सतात्मानं योगी विगत कल्मषः सुखेन ब्रह्म संयम स्प्रशम् अद्यन्तं सुखमनुष्णुते सर्वभूतस्य मात्मानं सर्वभूतानि सात्मनि ईक्षते योगयुक्तात्मा सर्वत्व सर्व समधर्मशनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहन्न प्रणश्यामि ससमे नव प्रणश्यति सर्वभूतस्थितौ यो मां भजन्त्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौभं येन सर्वत्र समं पश्यति योऽर्जुन सुखौ वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽस्तु त्वया प्रोक्तः साम्येन मधुसूदनः एतस्याहं न पश्यामि सञ्जलत्वा स्थिरां सञ्जलं हि मनः कृष्णा प्रमाति फलवत्पृष्ठं निग्रहं मन्ये वायोरिव दुष्करं श्रीभगवान् उवाच असंशयं महाबाहो मनो दुर्निग्रहञ्चलम् अप्याक्षेन कौन्तेय वैराग्येन च गृह्यते अचैयतात्मना योगः दुष्प्राप्य इति मे मतिः वश्यात्मना तु यथा शक्यो वाप्तुमुपायताः अर्जुन उवाच अयतिस्त्रतो योपेतः योगाचलित मानसः अप्राप्य योगसिद्धिं काङ्क्षतीं कृष्ण गच्छति यविप्रष्टः सिन्नारविरमीव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मण पथि एतन्मे संशयं कृष्ण सेतुमर्हस्य चेतसः तवतन्यः संशयस्यास्य चेतानह्युपपद्यते श्रीभगवान् उवाच पातैनैवेह नामुत्रे विनास्तस्य विद्यते न हि कल्याणकृत् सिथु दुर्गतिं गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शास्त्रवती समः सुसीनां श्रीणां केशः योगपृष्ठोऽपि जायते अथवा योगिनामेव कुलभवति धीमतां वेदन्ति दुर्लभतरं लोके जन्म यतीसृशम् तत्र तं बुद्धिचयोगं लभते भवते हितं यदेत सततो भूयः संसिद्धौ कुरुनन्तन पूर्वाबायेशन तेनैव क्रियतेष कियवेषोऽपिशः ज्ञानशुरपि योगस्य शब्द ब्रह्मति वर्तते
प्रपयन्ता नात्यथा मानस्तु योगी शंसुत किल्पिषः अनेक जन्म संसिक्तः ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानी योगी मदोदितः कर्म यः साधि को योगी तस्मात् योगी भवार्जुन योगी नामपि सर्वेषां मत्ततेनान्तरात्मना श्रद्धावान् भव भज ते यो मां समे युक्त तमो मतः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे षष्ठोऽध्यायः आत्मसंयमयोगो नाम षष्ठोऽध्यायः।